श्रीगणेशाय नमः। अथ श्री हनुमत्स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः। विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः। विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः। विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा। तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः। विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः। विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः। विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः। विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरेः साक्षी जगत्पतेः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः। विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरेः साक्षी जगत्पतेः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थे लभते पुत्रं यशोऽर्थे लभते यशः। विद्यार्थे लभते विद्यां धनार्थे लभते धनम्। सर्वथा मास्तु सन्देहो हरेः साक्षी जगत्पतेः। यः करोत्यत्र सन्देहं स याति निरयं ध्रुवम्।